हतामपि सहस्रशीर्षं रासाक्षात् मदन्तं प्रक्षते संकर्षणाख्यं पुरुखं भूतीन्द्रियमनोमयं कर्तृत्वं कृत्वं च कार्तृत्वं चेति लक्षणं शान्तकरो विहातनीतिं वासयसेन कृतेः वैकारिकं कृद्वाणाम् अस्तु विनिर्जायकं यत्संकाव्यप्राप्तं व्रते कामसम्भवः युद्धानिरुदाख्यं ऋषिकानामितीश्वरं साधिर्मीश्यामं श्राद्धं योगिवीशनेः तेषात् प्रश्नादः बुद्धित्वतभुस्मते त्रपुसंप्रणिविज्ञानं मद्रणाणमिमुग्रः संस्योऽथ विप्रासो निस्सङ्गस्मृतिरेव च अस्मातित्वकते वृद्धः लक्षणं पृथक् पृथक् तेजसानिन्द्राणीवं क्रियाजान्य विभावसः प्राणस्य हि क्रियां शक्तिर्बुद्धिविज्ञानसिताः कामास विक्रणानां भगदुर्योतितां शतमात्रासानां श्रोतं च शब्दकम् अथार्थिमं शब्दस्वं दृष्टिनिर्मेव च तस्मानं नभशो लक्षणं कबलयो विदुः भूतानञ्चनादस्वः भारन्तमेव च परन्द्रतिवितस्तं नवस्मृति लक्षणः नवशं शब्दम् आत्मा लगत्यां पूर्वतः स्पर्शो भवतो वायुः च सक्रियः मुदत्वं कठिनत्वं च चेतमुष्णतमेव च एतस्मै सर्पस्त्वं तत्र मात्रं नभस्ततः चालनं विहनं प्रातर्नित्यं दशेन शब्दयोः सर्वेन्द्रनामस्तं वायो कर्माभिलक्षणं वायस्सं अस्पृस्त मात्रादुतं दीरिताभूतं समुत्तं तस्तेषं चक्षुरूपोलमक्षणं द्रव्याकृतत्वगुणता व्यक्तिसंस्थामेव च तेजस्त्वं तेजसा स्वाध्वे रूपमात्रस्य वृत्तयः भूतनस्य भवतानां यश्वानसि प्रीडाः भवतां सुप्तमेव इदानीमिलस्तनः यदोदितं कषायो मधुरस्तिक्तः कट्वलमिति नो कद्याः भौक्तिकानां विकारेण रसैको विभिद्यते तद्देन पिण्डं च तृप्ति प्राणसुत्तमं तापापदो भूजस्य संभृत्यस्य सत्विकाः रसमात्रा विकर्णां तसमुदेमियोतितां गन्धमात्रं भूतस्य घ्राणस्तु गन्धकः कारं बुरितसभ्यः इदामेदिह पृथक् दव्यावेशनब्दः दग्धेको विधीयते भावनं ब्राह्मणस्थानं धारणं सद्विषेणनं शरसत्तो गुणविभेदः पृथिवीति लक्षणं नभो गुणविशेषार्थो यस्य शत्रुतमुच्यते वायुर्गुणविशेषार्थो यस्य तवर्षनं विदोः तेजो गुणविशेषार्थो यस्यं चक्षुच्छिन्यते अभ्यगुणविशेषार्थो यस्यं त्रसनं विदोः भूमेर्गुणविशेषार्थो यस्य च घ्राणुच्यते परस्यं दृश्यते धर्मो तास्मिन् समन्वितः अथो विशेषभावनां भोवेवो लक्ष्यते एतासं यदा वरः वदान्ति सत्त्वे कालकर्मगुणोपेतो जगदारीर्विस्ततः तस्मादिदं युक्ते अभ्यो मन्ये चेतनम् उत्तम पुरुषो यस्मा युतासे मे विराटम् इदं भवता प्रमुखः ईदण्डं विषयाक्षं प्रविदियोत्तरे त्वयादिभिः प्रवृत्तं प्राणेनामृतविभिः यत् लोकविताणोऽयं रूपं भगवतो हरिः हिरण्यमन्दाडकोशा विधामश्रीलो स्यात् तमामिश्यं महादेवो बहुदानविधि दुःखं निर्वितस्यं प्रथमं मुखं वाणी ततो भवत वाण्यावर्णन्तो नासे प्रणतो घ्राणैतयोः ध्यानादसविद्यातां मक्षिणीचक्षुरीतयोः तस्मात् सूर्योऽभ्यविदीता कर्णोऽसोक्तं ततो दिशेः निर्भीदं विराजास्तं गोवश्चे विदास्ततः तत्औषधवस्सानां शिशिन्न निर्वेदिततः एत संपदा भवतः
इदानीमेगुदं गुदपानोपानसं मृतलोके भयङ्करः हस्तो चौर्यविद्वलं ताभ्यां तदस्फुरतातं पादस्थो निवृष्टिताम् अतिसभ्यां ततो हरिः नासंनिभन्तः ताभ्यो लोहिताभृतं नतस्तं सम्भयसुन्दरं दस्तिभिलिपितं श्रुतिपासीत्तः ख्याता समुस्ते यो भूतम् अथा संहृतं भिन्नः तद्यात्मन्तित्तमं मनश्चन्द्रमा जातो बुद्धिर्बुद्धिगिरां पतिः अहङ्कारस्थोर्दृष्टितं चेतस्तोमि भवतम् इति हन्यस्तां देवा नेवास्ते सेवि सकलं पुनर्विविसम्मुखानि स्थानि मे क्रमात् उपहनिवार्चामुखं वेजे नोदिष्टेदि विराटं ध्याने नासिके वायुरताचे मे विराट अक्षरे चक्षुदान्दित्यो नोदिष्टे मे विराट श्रोत्रेण कर्णोदेशो नोदिष्टे मे विराट त्वचं रोमभिर्यो सद्यो नोदिष्टदा विराट रेतसा शिल्पन्तु नोदिष्टां मे विराट गुदं मृत्युरूपाणीनं नोदिष्टते मे विराट हस्तबिन्द्रो बलिनेवं नोदिष्टात् मे विराट विष्णुर्गत्यैव चरणो नोदिष्टते मे विराट नाडिनद्यो लोहितेनं नोदिष्टते मे विराट विरामचन्द्रं निस्तः नोदिष्टते मे विराटं जगं मनसा चन्द्रो नोदिष्टदा विराट बुद्ध्या प्रमापि हृदयं नोदिष्टते मे विराट बुद्धिविद्वां हृदयं दृष्टे मे विराटः चित्तेन हृदयं चेत्यः क्षेत्रज्ञं प्रविश्यतां विराट तत्रैव पुरुषः शिलादुतिष्ठतः यथा प्रसूतं पुरुषः पाणिन्द्रयां वयोनिधः प्रभन्ति विनायेन निर्वायतो तोजसां तस्मिन् प्रतियागात्मानं धियायो प्रवृत्तया भक्त्या विरक्त्या ज्ञानेन चिन्तात्मनि चिन्तयेत् श्रीमद्भागवती महापुराणे पारमहंस्या संहितायाः तृतीयस्कन्धे कातिले तत्समान्ये खण्डे चतुर्थ्यायः हरि ओं तत्सत् वृन्दावन बिहारी लाल की जय। श्री भगवान वाच प्रकृति अस्थोपि पुरुषो नांचति प्रकृति गुणैः अभिव्यक्तानां वक्तव्यः इदानीं मनोरथः यस्मिन् देहि तमः जस्या भवते मे प्रमुखः यस्साकृते नमः अञ्जाने कर्बतां शैवीशन्नभक्तः इदानीं मुञ्जते अहङ्क्रियान् विभूतात्मा कर्ता सर्वमते तेन संसारपदवीं वसुवित्ति निवृत्तः प्रसङ्गिके कर्मोद्ये सता योनिसः अहिदृष्टे निवृत्तेन इदानीं निवर्तते ध्यायतो विषामानस्य स्वप्नेतनमा यथा अतीव सुनिश्चित्तं प्रसक्तमस्तां पथि भक्तियोगेन तीव्रेण विरक्त्या च निदतं यमाद्रिवो पथिरम्यसंश्रद्धान्वितः मयि भावेन सत्त्वेन मत्कथाश्रवेण च सर्वभूतसमत्वेन निर्वेण प्रसङ्गतः ब्रह्मचर्येण मौनेन स्वधर्मेण बलीयसा विदक्षेण लपल्वेन सन्तुष्टो मुनिः विमुक्तिशरणं शान्तो मित्रकर्णम् आत्मानं शाणबन्धे च देहेऽस्मिन् प्रतिगृहं ज्ञाने दृष्टत्वेन प्रकृते पुरुषस्य च निवृत्तिं विद्येष्टवाणो धुरीभूता दर्शनः उपलब्ध्याम् आत्मानं चक्षुदृष्टिनिकादृशः मुक्तलिंगम महसदाभ्यम शमति प्रतिपद्यते अस्तु बंधुस्तमसक्षु सर्वानुपस्य मे वितम यथालस्तन आभासः अस्थले से मे दृश्यते शाभासेन तथा सूर्यो यदस्तेन देवी स्थितः एवं त्रिदहंकारो भूतेन्द्रिय मनोमये स्वामिनस्ते तदासनं तावेन चादृशः भूत सूक्ष्मेन्द्रियोद्वः इदामीन्द्रया येन वस्यति यतस्त्रः बिन्दोनिष्क्रियमहं मन्यमानस्तास्मा नष्टो नष्टि मनिवृखा नष्टि अहङ्कृते दृष्टां नष्टि वीतमितावरः एवं पृथ्वीस्तात्मां शावतां प्रतिपद्यते
साङ्करसङ्ग्रवस्य व्योमनस्तानुग्रहः देवहूतिरुवाच पुरुषं प्रकृतिब्रह्मण्य विमुञ्चति कहिचित् अन्योपाश्रवताच्चं नित्यानन्दानयो प्रभो यथा गधस्य भूमेश्च नो भावो व्यतिरेकतः अपामरसस्य यथा तथा बुद्धिपर्वस्य च अकृतः कर्मबन्धोऽयं पुरुषस्य यदाश्रयः गुणेषु सत्सु प्रकृते केवलं दिवसतत्कथम् क्वचित् तत्त्वामर्शेन निमित्तेन निमित्तदा इदम् अवृत्तं नः प्रत्युनिविष्ठते श्रीभगवानुवाच अमित्तं वित्तेन सर्वधर्मो सधर्मे ममात्मना त्रिप्रया मयि भक्त्या सुसंहृता चिरं ज्ञानेन दुष्टतेन वीराग्नेन बलीयसा तपोयुक्तेन योगेन त्रिवेणा समाधिना प्रकृतेः पुरुषेऽहं दहामानात्हर्निशं तिरोर्भवत्रीशनेकः अग्निचिन्निवारणिः भोक्तियोगेन यदा भवतः यस्यानां प्रतद्भवः यस्य देवस्य कृता दानां जीवितकरः निस्वाम्भं दत्ते स्वे महिनीशीतस्य च यथा प्रत्यस्सं प्रस्वापभूतः शै प्रतिबुद्धस्य नो विमोहाय कल्पते एवं वीतवस्य प्रकृतिर्मयि मानसं युजतो न प्रकृतः आत्मनामस्कहर्षितो यदि विमध्यासरतः कालेन महो जन्मना सर्वत्र जातवैराग्य आवृणभुवना मुनिः वीराणां भवतः मदत्तं परित्वारुमर्पसेन भूयसां निःश्रेषं संस्थानं केवलस्य महासुतं मां पल्यसे और शत्रुषा यदाने छिन्नस्यः विदानां भवतवस्वा इदानीं मनोरथा यदानो योगप्रसाद चेतो माया शुद्ध सविशत्रुजङ्गः अन्य हेतु सुमे गति स्वादम आंतक यत्र अमोद्भासः श्रीमद्भागवते महापुराणे परमहंस्या संहिताया तृतीय स्कंधे कपिलोख्याने संप्रत विशुद्ध हरि ओम तत्सत वृंदावन बिहारी लाल की जय। श्री भगवान वाच योगस्य लक्षणं मोक्षे सविदस्य निर्वात्मज मनो ये नेत्रं विधिना प्रसन्नं याति संपदम् स्वधर्माचरणं शक्त्या विधमार्च निवर्तनं देवालंकेन संतोषः आत्मविचानार्चनं गान्धर्वनृत्यस्य मोक्षधर्मस्तथा मितमिद्यादानो सासद्भिः क्षेमं च सीवनम् अहिंसा सत्यनिष्ठयं यावधर्म परिग्रह ब्रह्मचर्यं तपः शौचं स्वाध्यायप्रशासनम् मौनं सदा स्मरं यदा प्राणजयस्सनिः प्रत्याहारचन्द्रियाणां विषयात्मनसहृदिः स्वधिष्ठानामेकदेशे मनसा प्राणधारकां वैकुण्ठलीलाभिष्याणां सावधानं तथात्मनः प्रतिर्वेश्यं पथिर्वीणः दुष्टमत्सङ्मे पथं बुद्धया युतं शरणे जितप्राणो हृदत्ततिः गिराणां भवतः प्रमुखः शुचो देशे प्रतिष्ठाय भीतियानासनं तस्मिन् स्वस्ति समानीचं रुजकाशं भवेत् प्राणसंशोध्यमार्गः पुरकुम्भेन चेरिकेः प्रतिकूलेन वा चित्तं कृतास्तरमञ्चलं मनोचिरास्तिद्विजं क्षितास्तु योगिनः स्वान् यथा लोहं ख्यातजति विफलं प्राणामहि जस्वान्धां दाभिस्य क्लिबशानां प्रत्याहारेण संसर्गाः स्ते मे गुणान् यदा मनः स्वगृजं योगेन सुसमाहितां काष्ठां भगवतोऽध्यायेत् सानाग्रावलोचकः प्रसन्नवदनां भोजं पदगर्भारुणीक्षणं नीलोपदपदशल्याश्यामं सङ्घसरगदाधरं लसत्पङ्कजीकल्पं पीतशोके वशाससं श्रीवत्सपञ्चतं भ्रातं कौस्तुभात्मुक्तधरं यस्मिन् देहि भवतानां
प्रकम यस्मै मे कृताः देवस्य जातभूतानां इदानीं प्रमुखः यस्मै देहि मे जातः यदा मंदिर पीपया परितं पर्णमालयां रासकृतेन मे पुरम् कांचित् गुणोलसद्रेणी हृद्यां भोजविष्टरं दर्शनीयत्तम शान्तं मनोनयनं वर्धनम् अपि च दर्शनं शाश्वत सर्वलोक नमस्कृतं संतं वयसि कैशोरे हृद्यानुग्रहकारतं कृत्यन्तिरशेषं पुण्यश्लोकस्य कस्करं ध्यायेदेवं सम्रागं यावन्नचवन्नति मनः स्थितं प्रजदमासिनं स्यानं वाग्भासनं प्रेक्षणितं ध्यायेत् शुद्धभावेन चेतसा तस्मिन् लब्धपदं चित्तं शरवाव्यवस्थितं विलक्ष्येकत्रं संजों यादे भगवतो मुनिः संचित्तवेदचरणान् बिन्दं वज्रकुशब्दं सरोरचाददाढ्यम् उदत्तकलतं सन्नवजानां ज्योत्सनापहादतन्धकारं यक्षाणचानि सुसरितप्रदोकेन तीर्थेन मूर्तिकृतेन शिव शिवो भूत धन्यानुतं सलेच प्रव्रजः योजिरं भगवाचरणानविन्द जानुद्वयं दर्पणः दानजन्मयादस्वान् सबत्वान् विधात् उर्वाण भवतं दिनमान यद्यक्तं सलालिलं हृदय विभोरवस्य कुर्यात् पुरं सुवर्णस्यं सुभजनान् विजोषि अतिसकिका सभानभासो व्यालां विपरमसि वर्तमानकास्यि कलालपारप्रिभवनिदन्दवानां न हृदं भवनोक्सिमेन दूतः जातासि भवता प्रमुखस्य बाणः बवोडं हरिणस्तेन मुन्मंस्यः ध्यायेत् विदाक्षां नमूनं सौं यच्चामः विभूतिम् पुंसामयुर्मित्वां निदानेमि दधाननं कण्ठं च कौस्तुवर्णम् इदानीं भूषणार्थं कुर्यान्मखिलं महा इदानीं नमस्कृतं भावसंबन्ध्योगिरे पर्वतमेलनेन च निर्यातबहुशलापान् तदिसीदिति दिशहं शङ्खं च तत्सरूढवहं इदानीराहं समं ओमोदपि भगवतो दयिता समरितं दिदमातारभरिष्ठ यदा शोणितकर्दमे मालां मधुपर्कान् दृष्टाः चैतन्यतत्कमलं मनिष्यकण्ठे भृत्यानकम्पि विधेविधमूर्ते सन्ति ते भगवतो भदनानविन्दं यदस्ताकुण्डलबलितेन विज्ञोतानस्तम्भेन मातः यदीक्षन्ते कतभेप शिवानः भृत्या सुकपिलं साधजन्मः विद्याश्रयसन्दनेत्रः ध्यायतमनुवृतं जलोसूतं तस्याकृते मे घोरसस्तः स्त्रीमे क्षणो स्थिरनान् पुलप्रसादान् ध्याय चिरं मितसानुभवायां हासमहृदीन्मखिलमलकितभ्रः शोकासंसेन्द्रमाद्वारं सम्मोहनारिष्टं निजमायस्य भूमण्डलं मुनिकृतिमकरध्वजस्य ध्यानेनं प्रस्तं बहुलारपृष्ठः दासिन्नेमि विष्णुजितभवतः एवं हरो यदा सवानः भक्त्यादिद्वं प्रमोदात् अज्ञानस्तेन ममानहं सतिरिस्तेन सन्दवानः मुक्तासनं यदि निवस्तं निरक्तः निर्वाण वृक्षति मनसहसा यथार्चिः आत्मनस्तं पुरुषोत्तमेकं मक्षमतिवृत्तानुप्रवाहम् शोभिस्त्वामचर्मया न भक्तः मनसो निवृत्त्यादस्य संसवाहो इतस्कृतान् वृक्षनगरतः यस्मिन् काष्ठः देहं सौतमनोचरमः स्तमस्त्रीयपीत्वा सिद्धयो न जातः स्वे तदाग्निस्वरूपमं देवातु पीतमथः दीपसादपीतं वासो यथा परिकृतं मदिराणमन्ददाः देहेऽपि देवनिषागः खलु कर्म यावत् स्वाभङ्कमेव सासु प्रवक्षां पदियोगः सपाणप्रणस्ते भजते प्रतिबुद्धं नवस्तुः यथा पुत्रास्य चित्ताश्च पृथन्ति प्रतीयते आत्मेनाभिदाहेदं
वेदानि प्रसादक्षया यदानि संभवाताम् आतेने तथगुल्मात् भजिन्द्रियं कर्णादस्वः इदान विसंगितातम् आत्मा तथा विद्यः भगवान् विसंगितः सर्वभूतेष्टात्मानं सर्वभूतानि चात्मनि इतं भूतेषु तदात्मा शेषेण्यथा ज्योतिर्नाना प्रतीयते योनिनां रश्मिता आत्मा पित्तोस्थितः तस्मादिता स्वां प्रकृतिं देवी तस्मै त्रिकामः द्विभाग्यां पराभाग्या सर्वपेन वितिष्ठते। श्रीमद्भागवते महापुराणे परमहंस्या संहितायां तृतीयस्कन्धे कपिले साधुष्ठानां नामानुष्ठुत्याय हरि ओं वृंदावन बिहारी लाल की जय। देवाहुतिर्वाच लक्ष्मणं महादानिनां प्रकृतिपुरुषस्य च स्वरूपं लक्ष्मते मीशां येन तत्पारपार्थिकं यथा सांख्येषु कथितं यन्मूलं प्रवक्ष्यते भक्तियोगस्य मे मार्गं प्रभो विरागो येन पुरुषो भगवन् सर्वतो भवेत् आचत्रं जीवलोकस्य विविधा मम संस्कृतिः कालेश्वरस्यं परेखां यदा न स प्रस्फुरन्ते स्वरूपं बहुत्कुर्वन्ति यद्भेदुकुलं जनाः लोकस्य मिथ्या च तेक्षुषः ऋषस्य प्रसतं तस्यानश्रये श्रां च संक्रमस्य दीर्घां त्वविलासि किल योगाभास्करः मित्रवाचम् इति मातृवचः लक्षणं प्रतिनद्यं महामुनेः आभासे पुरुषश्रेष्ठो कृताकृन्नन्दितः श्रीभगवान् वाचम् भक्तियोगो बहुविधो मार्गे भार्मिनि भाव्यते शभान गुणमार्गेण पुंसां भावुभिद्यते अभिसाध्यां यो हिंसां दम्भः मात्रमेव वां शरम्भे विद्रभावं विप्रसात् तामसः विषयानाभिसाध्य यशेश्वरमेव वा आचार्यदोषे वेद्यो मां प्रतिभावसराजसः कर्णहंसमुद्देश्यः परिश्रमणे त्वादर्पणं ये दत्कृति मा पृथक् भावस सात्विकः मद्गुणश्रुतिमात्रेण मयि सर्वभासये मनोरृतिविचर्या यथाग्निं सावसो बुधो लक्षणं भक्तियोगस्य निर्णस्य हृदादुकम् अहेतुक्यं व्यवहिताया भक्तिपुरुषोत्तमे सालोक्य साष्टिसां रसिरुर्मे कल्पत्वात् दीयमानां गृह्णन्ति विना मत्सेवन जनाः स एव भक्तियोग्याम् अद्यतिकम् उदाहृतः येनातिवृत्तं रिगुणं मन्मादपद्यते निशिवीतैर्निमित्तेन स्वधर्मेण महीयसा क्रियायोगेन शस्त्रेण नित्यहस्त्रेण नित्यशः मणिदेवीः दर्शन अस्पृश पूजास्तु विवन्दनेः भूतेषु मदवानवयाः सत्त्वेना संगमेन च महता बहुमानेन दीनानामनुकम्पया मैत्रा चैवात्तल्वेषु यमेन नियमेन च आध्यात्मिक शृण्वान्नः संकृतानस्तमे आर्जेन प्रसंगेन निरहक्रिया तथा मर्दमणो गुणैरीतिः परिषद्भिः आशयः पुरुषस्य अंजाभ्येति श्रुतमातृगुणं हिमां यथा वातरथो घ्राणं मावृणिके गन्ध आशयात् एवं यो व्रतं चेतो आत्मानं विकार्यत अहं सर्वेषु भूतेषु भूतात्मवस्थितः सदा तत्त्वज्ञानं मामर्थः विचारविम्बडनम् यो मां सर्वेषु भूतेषु सन्तमात्मनीश्वरं हित्वार्चं भजते मूर्धा असदेव जोहिते सः विश्वतः परकाये मां मानिनो भिन्नदर्शिनः भूतेषु बुद्धिर्विश्यन मनः शान्तिं रक्षति अहमुच्चावचिद्रव्यः प्रयुतात् पानयथे नेवितुश्रितितोर्चायां
भूतग्रामवाणिनः अर्चादार्चितरहं माम स्वकर्म कृतो यावन्यवीरस्वनिधिं सर्वभूतेषु वस्थिताम् नात्मसंपरस्परिंजः प्रत्येषि मेदितं तस्मिन्ददृशो मृत्यु विदधिभयमूलनम् आमां सर्वभूतेषु भूतानां कृतालयम् अर्णाश्रमाभ्यां प्राभिनीन चक्षुषां जीवा श्रेष्ठा है जमानां तथा प्राणवृतं शुभे तथा च सचित्ता प्रस्थम् इंद्रमेधितयः तत्रापि सर्वेदिभ्यः प्रवणानस्वसवेदिनः तेभ्यो गन्धविदं श्रेष्ठास्ततः सद्विदो वराः ऋग्वेदवित्तरतस्सः ततस्सो योजतः तेषां बहुपदां श्रेष्ठा चतुष्पादस्तु द्विपात् ततो वर्णानस्त्रिचत्वारम् असेथां ब्राह्मणोत्तमम् ब्राह्मणे सति वेदज्ञो आत्मज्ञानविस्तृतः अर्थशास्त्रचेनाततः श्रेयान् स्वकर्म कृतो मुक्तसंगतो भूयान् दुग्धाधर्मात्मनः तस्यामभ्यं शेषक्रिया आत्मनं निरन्तरः मभ्यतां पुंसो मयि संगस्ते कर्मणः नो पश्यामि परं भर्तुर कर्तुनो समदर्शनातां मनेस्तानि भूतानि प्राणमेति मानसयम् ईश्वरो जीवकलया प्रविष्टो भगवानिति भक्तियोगस्य योगश्च मया मानव्यद्विदितः यो तेनेवं पुरुषः पुरुषं व्रजेत एकद भगवतो रूपं ब्रह्मणः परमात्मनः परं प्रधानं पुरुषं देव कर्मविचिष्टितं रूपभेदासदं दिव्यं काल इत्याभिधीयते भूतानां महदानिनां यतो भिन्नदृशामि भयम् यो अन्तः प्रविश्य भूतानि भूतिरत्याखिलाश्रयः स विख्यानस्योभिज्ञो असो कालकृतया प्रभो नो चास्य कस्यद्देशो नो देशो नो च बान्धवः अविस्वात् परमतो असो प्रमत्तः जन्म कृतं कृतः यद्वासाति देव वतोऽस्मिन् यद्जातः यद्भाष्यन्तु देवो भगनो भाति यद्भवानात् यदस्वते भीतां लतास्तोषाधीशः स्वे स्वे काले विहृतन्नि पुष्पाणि च फलानि च असरन्ति सरितो भीतां नोत्पत्ति ददृशतः अग्निदन्धे श्रीराणं निर्मज्जति यद्मातः नभो ददाति सुसतां पदं यदा निमिदायतः लोके स्वदेहं तनुते महान् सत्त्वान्मावृतम् गुणाभिमानिवो देवाः सर्गादृश्यमृद्धनात् प्रसन्तियुगं देशाहं पश्येति चराचरं षण्डोऽन्तकरः कालो अनादित्यो दिविकृपयः जन्मजनेन जन्मान्यं विद्यमानन्दकम् श्रीमद्भगवतो महापुराणे परमहंस्या संहितां तृतीयस्कन्धे कपिलोक्तिपाख्याने एकोनविंशत्यध्यायः हरि ओम तत्वृंदावन बिहारी लाल की जय। कपिलवाच तस्यैतस्संजनो नूनं नायं विदुर्विक्रमं काद्यमानोऽपि बलिनो वारे विधना बलिः यं यमर्थम् उपादत्ते सुखेन सुखहितवे तं तं धूनेति भगवान् रसाने यत्कृते यन्द्रस्य देहस्य शानुबन्धस्य दुर्मतिः ध्रुवाणि मन्यते मोहात् कृच्छेत्रवशूनि च जन्तके विवीतस्मिन् यां यां योनिमृपजेतं तस्या सौलभते निवृत्ति च विरच्यते नरकस्थोऽपि देहं मे मुमाश्रिते मिच्छति नारक्यान्निरतो सत्यां दे माया विमोहितः आत्मजायुतासारः पशुद्रविणं बन्धुसं नृत्यं मुदलहृदः आत्मानं बहु मन्यते गिराणां महान् शद्रगानस्रवाङ्गम् ईशामुद्रो महादिना करोत्तोत्तरितं मूढो द्वितानि दुराशयः अस्थितं महमेज्ञेयं स्त्रां च मानया रहोर्चित्तां कल्पापि शिशनां कलभैषिणां
गृहेषु कूटधर्मेषु दुःखतन्त्रे स्वतन्त्रतः कुर्वन्त दुःखप्रतीकारं सुखमन्मते गृहे अथैरापादितिर्गुव्या हिंसितस्ततर्काणां पुष्पणाति येषां पोखेन शीघ्रं भुव्याददा स्वयं वार्तायां विपन्यासां दाने पुनः पुनः लोभात् भीतो निसंशयः प्रार्थितुते स्पृहम् कुटुम्बभरणाकल्पमन् भाग्यो वृथोद्यमः श्रियाहीनं कृपणोद्यात् स्वीस्त्रीमूढभिः एवं स्वभरणाकल्पं तत्तलात्रस्तथा नाद्रियन्ते यथा पूरं कीनाशमिव गोचरं तत्रान्विदोभिर्माणः किं वेषमृते जर्योताभिस्नेहे मरणाभिमुखो गृहे आतस्ते परहन्तः गृहपालीवाहरणम् आत्मजातं प्रतिभारो अल्पचेष्टितः वायुनोक्तम् उत्तारः कम्पसङ्ख्यानाडितः यदानकांसकण्ठेन इदं भुर्भुरायते एवं भवतस्वनः श्यानष्टिप्रवितं शबन्धभिः ज्ञानमेतमृतेयः कालवेशमे गतः एवं कुटुम्बभरणे व्यपृत्ता जितेन्द्रियः मृज्यते सुरतां स्वान्मे साध्विः यमदूतो तदा प्राप्तो भीमोस्तरवीक्षणो सदृष्टारितस्य शुक्तेस्य विमुञ्चितः यतानेहम् आवृत्य पाशिर्बन्धवा गले बलात् नयतोद्रगमध्वानां दण्डे मराधवा यथाः तयोर्भिन्दानस्ते तु पयोः पथि शिभ्रं मतोधरशमानशनं छत्री परितो कर्दमनाननीलेः शप्तमाना पथि तत्तवालुके कृच्छेन पृष्ठे कस्यातडित अश्चलशक्तोऽपि निराश्रमोदके तत्र तत्र पृच्छन्तमुच्छिदपुरित्युक्तः यथा पाप्यसानलस्थमायं योजनानां सहस्राणि नवतिं नम चाध्वनः निवितं तरभाव्यं वां नीतं प्राप्नोति यातनाः अदीपनं स्वर्गात्राणां वेष्टिरोते कृतद्भिः आमत्सन्तानं कपे चकत्वं परतोऽपि वां जीवतश्चात्र भृत्रारः स्वगृध्येयं प्रसादवन्ये अस्पृश्यकान्देशानभक्तिः सातमेस्त्वं विश्ववनं कृन्तनं चावण्योऽभ्यसो गदाधिवीरापनं पातनं गृशृङ्गेभ्यो रोधनं चामुगतयोः यावस्मिस्त्रामतिस्त्रवः रोर्वास्तां यातनाः भुङ्गते नरो वा नारी वामितः सङ्गे निर्मिताः अत्रैव नरकः स्वर्ग इति माता परीक्षते या यातना वै नारकृत्या जाले प्रलक्षिताः एवं कुटुम्बिभ्यान् उदरं भरमेव वां तीसरे जोहिं विप्रीत्यः भुक्ति तत्फलीदृशं एकः प्रवृद्धन्ति ध्यान्तं विचवेदं सदकेवरं फूलसलेदपापेत्यो भूतदेहेन यद्भूतं मां देवनाशालितं तस्यं शमनं निरये पुमान् भुक्ते कुटुम्बशोषस्य हतवेनेवात्करः केवलेन हरमर्धेनं कुटुम्बे विषत्वकः यादिजीवोतस्त्वः चरमैतप्सः पदम् तदस्तान् यावत्तनं इदानीं धनदायः क्रमशः संक्रम्यं प्राणिवृञ्जितः श्रीमद्भागवते महापुराणे पारमहंस्याः संहितायाः तृतीयस्कन्धे अलोक्यायनं कपिलां विंशोऽध्यायः। हरि ओं तत्सत् वृंदावन बिहारी लाल की जय। श्री भगवान वाच कर्मणा देव नेत्रेण जंतु देहोनुभक्तये स्त्रियां प्रविष्टमुदरं पुंसोमृतकनाश्रयः कललं तकानात्रेण पंचरात्रेण बद्बुदं दशाहेन्तु करकन्धो पेशण्डं वादतः परं मासेन्तु शिरोटाभ्यां द्वादामे विग्रह नखलोमस्ते चर्माणि लिङ्गचिन्द्रोदसद्भिः
चतुर्विधात्मनस्तप्तं पंचमे चतुर्भवः खड्गराजा किमीतः कुक्षु भ्रामति दक्षिणे मातृधान्यत्वजातः उदास्ते संपते सेते विनमति योगते श्री जंतुर्संभवे कुर्मभिच्छद सर्वांगः सौकुर्म्यात् प्रक्षिणं मूर्छापना पुरुषे क्लिष्टे सुतीमोहो इच्छनानां वर्णानां दुःक्षामादारुणेः मातृमुक्तिर्पुत्रष्टः सर्वाङ्गस्त्रिवेदनं कुलवेन समृतस्मिन् शेषं विहापितः आस्ते कृत्वा शिरः उच्चवर्णे व्युधरः कल्मषं स्वास्तां शकुन्ते मे पञ्जरे तदस्तानां प्रबुद्धः जनसतो दैमे भवम् यस्मिन् देवस्य भूतानां यस्यानि कृतानि स्वः समस्तेनं मे शरणं किं न विन्दते आरभ्य सप्तमान् लब्धबोधोऽपि वेपितः नेकस्तास्ते श्रुतिवातिर् इष्टा भूरि विशोदरः नाथमान ऋषिर्भृतः सप्तवर्ग्णिः कृताञ्जलिः अस्तु वितं तो विलक्ष्या वाचान्योर्तीव्रतः जन्तुर्वाच तस्योपशन्नवितु जगदीक्षायात् नानातनुभवी सदा नवीतं सोऽहं मृगामि शरणं भक्तमे येन्द्रियं गतिशयन्तनुरूपा यतस्त्रबद्धेव कर्माभिरावृतात्मा भूतेन्द्रस्यं यदीदवल्लभमयायाम् आस्ते विशुद्धविकिराणबोधः मा तस्माह देवसुतं नमामि यः पञ्चभूतरिचिते रहितः शरीरिक अछन्नो निन्द्रयसविदाचितात्मकोऽहं तेनाविकुण्ठमहिनामुसेत्तमेन वन्दे परं प्रतिभृशमुमांसम् जनासि भक्ति न भवतानाम् इदानीं भक्ति प्रमुखं यस्मिन् भ्रमणेन इदानीं भवति प्रमुखः इदानीं भवता लोकः तस्यादस्ति मे द्युतः भवतां प्रमुखं यस्यः इदानीं जायतः ज्ञानं भवति तेषः इदानीं से देवः सुलीकं विस्तृतांसः इदानीं प्रमुखः इदानीं विलस्पीपाश वयं मे भजं देवान्न विदुरे घृताग्निसागिनः विचित्रकपितः भूतस्य मे देहं छिन्नतोन्विषितं यः गणेशमानशान् निर्व्यास्ते कृपद्धियः यदा भगवन् कदानु ये निदृशी गतिशमो दशमाशिषः सग्राहितपृथ्वीनं दानभवाद्वेषेण अविशनेव दृश्यन्तु कृतिनिशो दीननाथः पुनां लस्यं कुर्यातं कसस्य दिखनायां ननु सप्तवग्निः सायदिके दमशरीर यरपेष्वतीः यस्तास्मतमं पुरुषं पुराण पश्ये विदर्दे चेत्मपि प्रतीतं सोऽहं वसन विभोज समासः गर्भाननिर्गसे बलिर्कूपे यज्ञानसमूलः देवमाया मिथ्यारितं से संसति जनितत् तस्मादहं विगतविलक्पुरीशः आत्मानासु तमसंशयदातनेवं भूयो यथा विशदेत कन्दः मां विवस्यति साधुपादः कपिलवाच एवं कृतमर्धवे दशमासंस्तुवंसऋषेः श्रद्धाचिपत्वाचीनं प्रसुप्ते श्रुतिमारुतः तेनावष्टश्रेष्ठसहसा श्रुतवातं भवते पुरुखं यदानं भवतः प्रमुखं विस्मानि देहितमः अतः स्मृतिः पतितो भूममूत्रे विष्टा भूरि चेष्टते रोपयन्ति गतिज्ञाने विपरीता गतिं गतः प्रच्छन्दं विदुषामानः इदानीं जनेन च अवृतनं भवतः प्रस्वाम् इदानीं मीनतः इदन्न भवतः प्रमुखः सायितो निस्त्रिजातः स्वदेने दूषितं भवतान् प्रमुखं जस्वः कृणानि दीयतः सहितो न जन्तुः स्वदेशे दूषिते निशाकण्डेन याणां यतानि ज्येष्ठने तदुत्तानां दंसां मंसृतो नादयः रुदन्तं विज्ञानं त्वं कृते मे यथाः
यदानां नित्यमेवः शेषभुक्तया दुःखं पौण्डमेनं पौण्डिनस्यमेव च अवलब्धापि सुज्ञानं इदानीं मुनयः सचार्पितः सह देहेन प्रथमानेन मृन्मणां करोति विग्रहं कामी कामिष्वन्ताचात्मनः भुक्ते पंचविरारब्धे देहे देहाश्रवोकृतम् आत्मदेहग्राहं करोति कुर्वति मतिम् तदर्थं करोति कर्म यद्धो याति संसृतं योनयाति ददसोलिं विद्याकर्म बन्धनः यद सद्भिः पथि पुनः शीर्षणोत्कृतोद्यमे अस्मिन् तोरं ते जन्तु यश्चान्विश्री पूर्वतः सत्यं शौचं दया मौनं बुद्धिः स्त्रीर्यशः क्षमा समोदमो भगस्येति यत् सांज्ञाति सक्षयम् तेष वसान्तेषु मूढेषु खण्डितात स्वसाधु संगम न कुर्याचेक्षेषु योषिकृत क्रीडा मृगेषु च नो तथा स भवेन्न मोहो बन्धनाचान प्रसंगतः ये चित्सृङ्गा यथा पुंसो यथा संघतः प्रजापतिः स्वादोहितं दृष्ट्वा तद्ऋषितः रोहितवतामसो वत् भासुरुक्षिमिततपः इष्टेषु नो निकटादिपुमानं दिशि नारायणमृते दिशमायां बलं पश्य मायां स्त्रीमयां दिशां या करोति पदाकानं दिशेन केवलं शृङ्गं च पर्यादं प्रदातु मे जातुः योगसंपारं करुणा रुक्ष्मे नैवेद्यकः मत्सेव्यापतिलब्धा वदन्ति च मे स्वयं इदानं भवत प्रस्वाणां दाने प्रमुखः योपयाति शनिर्मार्या योषिद्धे निवृन्नितां तमेक्षेतात्मनुमृत्यं तृणीकृतयाभितं यामन्यते पतिं मोहानुगानमासुराणां स्थित्वं स्त्रीसङ्गः प्राप्तवित्ताद्वैतपदं तातात्मनुद्रियाणां मत्स्यगृहात्मकं देवी प्रसादितं मृत्यो मृयो वर्चनं यथा देहेन जीवं भूतेन लोकाल्लोजक्रमणव्रजनं भुञ्जानेव कर्माणि प्रवृत्तवृतं पुमान् जीवो हस्यानुगो देहो भूतेद्रे मन्मोन्मयः तनिरोधस्य मरणानां भार्वसो सम्भवः देवानस्ततः देव्यो योगत्यां ये यदा तस्पञ्चत्वमादात्वं रतेन दर्शनं मां यथा क्षणो द्रव्यासं दर्शनायोग्यता तदा तदेव चक्षुषो दष्टः योग्यातने मानसः कामन्नकार्यसन्नासो नौकाग्निशम्भवः बुद्ध्या जीवगतिं धीरो मुंसे चरेदिह शम्यदर्शनया बुद्धया योगवीरादिमुक्तया वाचादितं लोके श्रीकलीवरं श्रीमद्भागवती महापुराणे प्रभंस्यासंहितायाः तृतीयस्कन्धे कपिलोख्याने जीवितग्रन्थिं नैकोद्विंशतोऽध्यायः। हरि ओं तत्सृवृन्दावन विहारी लाल की जय। कपिलवाच अथ यो गृहे मेध्यानां धर्मानिवासनं गृहे कामार्थं च धर्मान् स्वान् दोग्धीभे प्रथितान् सा चापि भगवताकारम् अमूढं परां सम्मुखः यजते क्रन्दो विद्यदेवानां पितृश्रद्धान्वितः तक्षयाक्रान्तमतिः पितृदेवव्रतः पुमान् गत्वा चन्द्रमसं लोकं सोमपाः पुनरिष्यति यदा चाहनिश्चायां शेतीन्वाशमनोहरिः तदा लोकालयं यान्ति तयेत गृहो विधानां ये स्वधर्मान्न दुहान्ते धीरा कामार्थहेतवे ये शृङ्गन्यस्तकर्मणाः प्रशान्ता शुद्धचेतसः निवृत्तिधर्मनिरता निर्ममानगङ्करकृताः स्वधर्माख्येन सत्त्वेन परिशुद्धेन चेतसा
शुरिदारे निन्ते यान्ते पुरुषं विसतो मुखं परादेशं प्रकृतः असेव्य भावनं दिव्यादशानेयः वल्लभ्रामणस्तुते तावत् स्याते लोकं परस्य प्रचकिन्तिकाः क्षमायते न मयभार्थं भौमादेशे प्रयुक्तं संगृतः अव्याकृतानदीशान्ति जहिर्मे गुणयत्यात्मा कालं परानसंख्यं मनुभूयं मे स्वयं भवो एवं प्रत्येन भगवन्तं मनुप्रद्विष्टिता योगिनो जतमरुणमनसो विरागाः तेने साकतं पुरुषं पुराणं ब्रह्मप्रधानमुप्यानगतान् विमानाः अथं सर्वभूतानां वेशितिर्वितायां श्रुतानुभावं शरणं व्रजमः दाभावेन मे भामिनि आदिस्थित्राणां यो वेदगर्भसहर्षिषं योगेश्वर कुमाराद्ये सिद्धियोग प्रवर्तकेः श्रीदिष्टं भावेन निसंगे विकर्मणा कर्तिमात्मनं ब्रह्म पुरुषं पुरुषर्थवः यो सन्तजङ्गदाभावहं पुनः काले कालवृत्तिनां चाति गुणास्त्रे यथा यथा पूर्वे प्रजायते ईश्वरी परमेष्ठं च ते अपि धर्मनिवृत्तं निवेशं पूर्णयान्ते गुणव्यत्करे सति ये सिंहास मनसः कर्मो श्रद्धान्विताः कुर्वन्ति प्रतिज्ञानं नित्यापि नो कृततः रजसा कुण्ठमनसः कामात्मनुजितेन्द्रियाः पितृयद्यनुजनं ग्रीष्मभृताशयाः त्रिवर्गिकास्ते पुरुषा विमुखा हरिमेधसः कथायां कथयोनुर विक्रमस्य मधुद्विषः नूनं देवे निगीतयाते चार्युक्त तथा सुधां हित्वा शरण्यासगाथा पुरुषामिवङ्कुजः दक्षिणेन भ्रमणेनं पितृलोकं व्रजन्ति ते प्रजामनु प्रजायन्ते क्षमयान्ति क्रियाकृतः ततस्ते क्षीणसकृताः पुण्यकामे मयदे सति पतन्ति विवसा देवी सद्दुर्वस्ति हूतदयाः तस्मात् त्वं सर्वभावेन भजस्व परमेष्ठिनं तद्गुणाश्रव्या भक्तां भजनेनां बुधः वासुदेवी भगवती भक्तियोगेन प्रयोजितं सन्न्यासो वैराग्यं ज्ञानप्रवृत्तिदर्शनं यदा संचित्तिमत्तेषु इन्द्रावृत्तिभिः नोपगते संयम प्रियाप्रियमित्युत सदेतदेदात्मानां निःसृङ्गं च वदर्शनं हेयोपायदैर्हित मारूढं पदवीक्षते ज्ञानमात्रं ब्रह्म परमात्मेश्वरं पुमान् मृयादिभिः पृथग्भाविर भगवान् की इत्यते एतानावियोगेन समग्रेण योगिनः युज्यन्ते विवतो हार्थो यद् संकस्तुकृत्सनः ज्ञानमेकं पराचीनेर इन्द्रे परं निर्गुणम् अवत्यार्थरूपेण भ्रान्ति शवनिवर्तिनाः तथा महानस्ते तं यस्तानेश्वरात् एकदशाविधस्सः वपुरण्डं जगत्ततः एतद्वे श्रद्धा भक्त्या योगाभ्यासे नित्यशः समाहितात्मानं शृङ्गो विरक्यता परिपश्यति इत्येतत् कथं गुरुभिः ज्ञानं तद् ब्रह्मदर्शनं येनानुबुध्यते तत्त्वं प्रकृतिपुरुषस्य च ज्ञानयोगस्य परिचेष्टो निर्गुण्यो भक्तिलक्षणः द्वयोपरीक्यम् एवार्थो भगवच्छन्दलक्षणः इन्द्रियं प्रतिदारेतो बहुमे गुणाश्रय एको ज्ञानेत्यं तद्वानं शास्त्रवर्तभिः म्रियाकर्तविश्रेणः निदान स्वाधिमानसने आद्यन्द्रप्रियणः सन्न्यासेन च कर्मणां योगेन विविधाङ्गेन भक्तियोगेन चैवः धर्मिणान् विद्धि निजः प्रवृत्ति निवर्तितान् आमत्तं बोधेन वैराग्येन बुधेन च
इयते भगवाने भी सगुण निर्गुणं सदृकः गौवाचं भक्तियोगस्य स्वरूपं च चतुर्विधं कालस्य सर्वव्यक्तः अतवेति जन्तुसः जीवसंगोजितः कर्मे निर्मितं यशस्संप्रवेशान्ता नो वेदगतिमात्मनः नेतल्यापदेशेनः इतानि विनियात कर्चितः नस्तद्व्याभिन्नाय च गन्धर्वजाय च नो लोलुपायुपरि कीचेन गृहिरुद्धचेतसि ना भक्ताय च मे दातु मदमुक्तद्विषामपि श्रद्धानाराय भक्ताय विनिताय मे सुखे भूतेषु कृतमैत्रेश प्रवाणमेतयः वरिशान्तयः दिवात्याः दृश्येषु च स्मान् प्रेषा प्रियः वस्त्वं श्रद्धापुरुषं सकृतः यो बाधयते वश्चित्तः सेदिपादिनी च मे श्रीमद्भागवती महापुराणे पारमहंस्या संहितया तृतीयस्कन्धे कापिले स्वादिंशतोऽध्यायः हरि ओं तद्वृन्दावन बिहारी लाल की जय। मद्रिवाच एवं निशम्य कपिलस्य वचो जनत्रिः सा कदमस्य दैताकिलं देवहूतिः विश्रमस्तोमोपटलां कविवरस्य दृष्ट्वा तेषां सिद्धिभूमिं देवहूतिर्वाच अज्ञापसो न सलिलेशयाणां भूतीन्द्रियात्मा मयं प्रकोशते गुणप्रवाह सदेशबीजं दद्धोषयं यदुतागणजातः सै विश्वस्य भवान् विद्यते गुणप्रवाहेन विभक्तवीर्यः सर्गानिदं प्रतिथा न सन्धि दत्तमीश्वरो अकतसहस्रशक्तिः सतभूतो मे जठेन नाथ कथं तु यशोदर एतदासीत् विश्वं युगान्ते प्रवक्त्रैकः शीते स्मयार्षिर्विवादानः त्वं विहत्र प्रसमातपापणा निदेशभाजां च विभो विभूतये यथावतासं शुक्रानदाय अस्यान्वन्येन लभते ईशान विंशति भवता प्रमुक्षः इदान श्रवणा वनिलस्य जातः यदा नितग्राणमनुक्वचतीतः यते वीरस्वानमन् कल्पते कृतप्नस्ति भगवन् दर्शनात् अहो बत स्वपच अतो गरीयाण यजाग्राहे व्रतते नाम तुभ्यं यस्तं शोभं सत्प्रणाना ब्रह्मागणगुणन्ति जेते तं त्वामहं ब्रह्म परं पुमांस पृथक्तस्थोस्ता तत्मे संविधानां ततेजसा दस्तगुणप्रवाहं वन्दे विष्णु कपिलं वेदगर्भं मैत्रेय उवाच इंदितो भगवानेनं कपिलाख्यं परं पुमान् वाचविक्ले नित्याहं मातरं मातृवत्सलः कपिलवाच मार्गिनानि मातस्ते सोऽसेभ्यो नोदितेन मे आस्थितेन परां काष्ठं जातेदतोत्तमे श्रद्धस्तेन महं दुष्टं यद् ब्रह्मादितिभिः येन भाम्भवं माया इदानीमेत्थितः मित्रवाच पित्रे प्रदर्शं भगवान् सतीतात्मनो गतिं स्वमात्रा ब्रह्मविदिन्यां कपिलयन्मते यतोः सा चापि तन्योक्तेन योगादशेन योगकं निश्रामपीडीं प्रसुप्त्या समाहिताः अक्षिन्नमग्राणं कपिशानं दृढान्पुलिकाटलान् आत्मानं सुप्रस्वां विव्रते चरणं प्रशम्य प्रजापते कर्तमस्यो ओप्यग्ने मे भृतं स्वगृहान् चिन्पुण्यं प्रार्थिवीमनिकेरपि हयं फेनानि भासय्यां दान्तारुपरि चन्दनाः आसनानि च हेमानि शुकरस्परस्त्राणि च स्फटकपिण्डेषु महामारिकतेषु च शत्रुप्रिया भावान्ते नर्नासि संवृताः विरुद्धानां कुसुमतेः रम्यं बहुरमुद्भवेः वृन्दारजिगुणं गान्ते मे कृतं यत्प्रविष्टमात्मानं धुन्दाचुराजगुः पापसंगलिन्दया तदमेनुपालितं
हित्वा तदिप्रसतमाख्यां निदानयोजसां किञ्चित् कलां वदनं हुतवीरेशनातुरः वनं प्रव्रजते पत्यान् वत्या बृहातुरा ततज्ञानभुनस्ते वत्से गुरुवं वतत्तला तमेव धयाति देववत्यं पतत्तं कपिलं हरिं बहुचाचरितो वत्स निस्पृशा तादृशे गृहे ध्यायतं भगवद्रूपं यदा ध्यानगोचरं पूतप्रसन्नवदनं समतिविवस्चिन्तया भक्तिप्रवाहयोगेन वैराग्येन बलीयसा युक्तानुष्ठानजातेन ज्ञानेन प्रहेतुना विशुद्धेन तदात्मानं आत्मां विशतो मुखं प्राणभूत्यातिरोभूतं मार्गुणविशेषणं ब्रह्मण्डे स्थितिं मतिर्भद्र यथा निवेशश्रयः निवृत्तिं जीवात्पतित्वेनं फलेशामृत्यवृत्तिभिः नित्यारूढसमाधित्वं प्रातिगुणसम्प्रभा नोऽस्मान्मित्रात्मानं सप्यदृष्टिनिपोथितः तहेतं प्रतं कोशो निदानद्वेषसम्भवात् बभोग्निचिक्षण्णः त्वमेव पावकहं स्वाहं तमो योगमयं मुक्तकेशं लताम्बरं देवगुप्तं च वबुधे वासुदेव प्रवेशितः एवं सा कपिलयोगेन मृते मे परम आत्मनं ब्रह्मनिवारण भगवन्ते वापः तद्विशान पुण्यतं क्षेत्रं त्रिलोकविस्तृतं नाम्ना सिद्धप्रदं यत्र सा सिद्धि प्रियोषः तस्यास्तकेन विधुरमार्गं मर्तं भूतसरितं स्रोतसां प्रवरा सौम्य सिद्धिदा सिद्धिसेविता कपिलोऽपि महायोगे भगवान् पितुश्रमात् मात्रं समुद्याप्यं राधेचेति संज्ञयोः सिद्धचारणां गन्धर्विर मुनिस्ते शरणो गणैः यतुष्मानं सुप्रेणः ताणिनिकेतिनः आसे योगं समाख्यातं साख्यासेद्विष्टितं त्रयाणापि लोकानां पुष्यन्ति समाहितः एतत् द्वैतं तातं इदानीन्तनबन्धवे कपिलस्य संवादो देवभूता सपावनः इदं दिनं शृणोते यो वेद्यते कपिलस्तिमं भगवते कृतवे शोकं प्रणिमेति तृणाः भूत्तं भगवत्पञ्चरं इति श्रीभागवती महापुराणे विशाख्यन् अष्टादशसहस्रा ब्रह्मस्यां एतां तिस्ते कपिलोख्यानिं विशुद्ध्याय हरि ओम वृंदावन बिहारी लाल की जय। मैत्र्युवाच मनो अस्तु शतरूपायां त्रिशः कन्यास्त जग्गिरे आकृतिं देवहूतिश्च प्रस्तुतिरिति विस्तृताः आकृतं रुच्ये प्रादां दविभ्रातमिति नृपः पुत्रिकाधामाश्रितं शतरूपानुमोदितः प्रजापति स भगवान् विजितस्तात्मी जनतम् मिथुनं ब्रह्माजस्य परमनेन स समाधीनां यतस्सो पुरुषं साक्षात् दुस्ताने मन्दकं यस्तेन भवतजातः यस्मै देहि नमो आन्यने स्वगृहं पुत्रयाः पुत्रं पितरोचिस्तं श्याम्भोमुतो युक्तं द्वितीया दक्षिणाम् तां कामनायां भगवन् अनुवायुसापतेः तुष्टायां सोमानपो वेदासात्मानां तोषं सन्तोषो भद्रमशान्तिर्स्पतिः इषमं कामविश्वः स्वतीवचने द्विषटः दुषितां नाम ते देवा आसन् स्व्याधां भुवान्तरे मरिचिमिश्रास्ते यज्ञः शौर्गणेश्वरः प्रियवृत्तो तानपादो मनुपुत्रो महोजसो तत्पुत्रपुत्रादित्यः मुनिवृत्तं तदनन्तरं देवहूति मदात्ता तदयामात्मजा मनुः तत्सम्बन्धी श्रुतप्रायं भवता गतो मम दक्षिणाय ब्रह्मपुत्राय प्रसूति भगवान् न मनुः प्रेक्षान्न कृतं सर्गं सुलभ्यां विततो महान् या कर्दमा सूता प्रोक्ता तब ब्रह्मर्षि पत्नयः
तासां प्रसूति प्रसवः प्रकोचमानं निबोध मे पत्नीं मृजस्ते कलां शुकसे कलमात्मजा कश्यपं पुण्यपाणं च योरोचितं मे जगतो पूर्णिमासूत बीरजं विश्वगं च परं तप देवकुल्यां हरिपादे इदानीं बुद्धि दिव्याहम् अत्रे पतन्यसुया त्रिजन्येषु यशंसुतान् दूतं द्रवासनं जस्य स्मात् सम्भवान् द्रवाच अत्र गृहे श्रेष्ठाः विस्तारमहेतवे किञ्चन कृष्ण ज्ञाता एतादमे गुरुं मैत्री उवाच ब्रह्मणा नोदितः श्रेष्ठा वत्विभ्रं विदाम्बरः सपत्न्याया वृक्ष कुलाटप्सि स्थितः तस्मिन् प्रसूतनस्तः कल्मषं शोककानने वाहिदृष्टं विद्यायाः इदानीं समन्वितः प्राणयमानेन संयम मनोपरिशतं मुनिः अतिष्ठेदिपादेन नन्दोजिलभोजनः शरणं तं प्रपद्येऽहं य एव जगदीश्वरः प्रजामात्मा महामह्यं परीक्षति चिन्तयन् तप्यमानं त्रिभुवनं प्राणयामैषादिगना निर्गतेन मूर्धे मूर्धनः समीक्षं प्रभस्य त्रयः अप्सरो निर्गतं सर्व सिद्धि विद्याधरो रगे वितानामस्तशब्दा सर्वमनपेययोः तद्रादुर्बालोन्भूलः युद्ध में मनमुनिः उत्तिष्ठं नपादेन रसं विमुक्तिमे मानुः प्रणम्य दण्डवत् भूम्यां पुतेन नञ्जलिः गृहस्थान् मे स्वीसुक्षे ऋषिचिन्तिनानां कृपावलोकेन मृतस्ते दीनान् प्लवितानां तदृशां प्रहिते नित्यं निदाने मुनिदक्षिणिः चेतत् प्रवणं युज्यन् स्वातिशयताञ्जलिः सलक्षणया सुप्तया वाचा सर्वलोकगरीयसः अत्रिर्वाच विश्योतभवस्तेर्भिभञ्जमाने मान्यापनिजगं भीतदेहाः तीव्रं विष्णु गिरिशानप्रन्तः अस्तेभ्यैव भवतामिहोतः एको मतेजं भगवन् विभुक्तप्रदानः चित्तकृते स च कथं योऽयम् अतस्त्रान्मतां भूतां मनुषो अपि दुरावृतं प्रतिनः विषम्मे मैत्र्युवाच इति तस्य वचः श्रुत्वा शिरस्ते त्रिभुवनाभवः प्रत्युहां सलक्षणा वाचा प्रस्येतमर्षि प्रभो देवाऊचुः यथा कृतस्ते सङ्कल्पो भाव्यं तेनैव नान्यथा संकल्पस्य ते ब्रह्मणो यद्विधायाति ते वयम् अथा सदृशं भूतास्ते आत्मजा लोकविश्रुताः भवितारो भद्रं ते विशन्ति चौति यशः एवं कावरं दत्त्वा प्रते जगमुचुरेश्वरा सभाजित्ता सतो सम्यग् दम्पत्यो न सौततः सोमो भुजक्षणेन दत्तो विष्णुरस्तु योगवितो दुर्वासाः संख्यो निबोधासन् प्रजाः श्रद्धा त्वङ्गसम्पत्नी चतुर्षु सूतकन्यकाः शिनीबाली कुहुराटा चतुर्थ अनुमतिस्तथा तत्र पुत्रावरापस्ततां धातो स्वारोचिष्यन्तरे उतद्यन् भगवन् साक्षात् ब्रह्मनिष्ठं बृहस्पतिः पुलस्योनगत्यमाल्यं मगत्यं च हविर्भुवे शोजन्मनिद्रद्विषः विश्रवासं महातपाः यस्य तस्य तक्षदेवः उपेदेते विरासुतः रावणः कुम्भकर्णश्च तथान्यस्ता विभीषणः पुलः सङ्गतिर्वाया तृणसूत सतीसूतान् कर्मश्रेष्ठं पर्यासांसो सहिष्णुनो च महामते करोति क्रियां भार्यां बालाख्यानसूयतो श्रेष्ठं श्रेष्ठी सहस्राणि जलतो ब्रह्मतेजसा ऊर्जायां जग्गिरे पुत्रा वसिष्ठस्य परं तपो चिक्रकेतु प्रधानास्ते सप्त ब्रह्मरसोमलाः
चित्रकेतु सुरस्ती च द्विजामित्रेव च स्वलघनो वसुद्यानो ध्वमान सख्यादयो परे चित्ते स्वरूपं पत्नीं लेभे पुत्रधस्त्रवं तज्जनस्य शिरसं भीर्गोवशं निबोध मे भीर्गोख्यात्या महाभागः पतन्ना पुत्रजनिनतु घातारं च विद्यातारं श्रीं च भगतस्पराम् आयाति यते चैव सूते मेरो सुहृत्तदा ताभ्यां तयोर्भवतां मृग अण्डप्राणेव च मार्कण्डेयो मृकण्डस्य प्राणद्वे दिशान्मुनिः कपिसंभार्गवो यस्य भगवानुशनासुतः त एते मुनयः लोकान् सेरभावयन् एवं कर्दमदार्हिस्त सन्तानः कथितस्वः शृणुवत श्रद्धानस्य साध्यः पापहरं परः मृषिते मनवि दक्ष येमे आत्मजः तस्यां सरजं दुहितः षोडशमललोचनः त्र्योदशाधमार्याय तथैकामण्डले विभोः पितृभ्या एकां युक्तिभ्यो भवान् के वर्षिदे श्रद्धा मेत्ति दया शांतिर तुष्टि पुष्टि क्रियोन्नतिः बुद्धिर्वेदात् विच्छिन्नः हेतुर्धर्मस्य पालयः श्रद्धा सोत सुमं मैत्रे प्रसाद भयं दया शांति सुखं मुद्दुष्टे समनस्य पुरुषूयतः योगं क्रियोदते परदं बुद्धिरिसूयतः मेघा स्मृति दीक्षा उच्छिमं हि प्रश्रयसुतं मुक्तिं सर्वणोत्पत्तिन नन्नारायण मे भीतिः ययो जन्म यदगनो विश्वं भस्येन से निवृत्तमं मनांसि कुभो वाताः परशेदु सरितु यद्रयः दिव्यहान्तं तुर्याणि पेतुर्को सतिष्ठयः मनुष्य संतुष्टाः जगन्धर्वो किन्नरायाः नित्यन्ति अस्मि स्त्रियो दिव्य आसेर परमङ्गलं देवा ब्रह्मादयः सर्वे उपतष्टिविष्टिव दीवाउचो यो न मधवान् जातवेदः यो रूपेदस्तन्नशनाय एतन्ने धर्मसदने विभूतनाद्य रासं पुरुषाय नमः परस्मै सोऽहं विष्णुं समानशिष्टान् सत्त्वेन पूर्णानमत्तेन तत्त्वः दिवास्कर्णेन विलोकेनं येनानमलं क्षिपाविन्दम् एवं सुरगणे स्थिता त्वं भगवानन्तवेष्टितोरो लब्धारलोके वर्चितानां दानचित्तो गन्धापमानाम् ताभिभोवे भगवतो हरेशयुक्तो भ्रागतो भारभव्यान् सम्भुवः कृष्णो यद् कुरुद्गहो स्वाहाभिमानसग्र यतानेजासलीनजिनियत् पावकं पवानसुस्ते उत्तो भोजतम् देव्योर्नद्दः सात्वतां चत्वारिंशे पञ्चतो एकादशात्मकं पितृपितामहे वेतानि के कर्मणि यान् वेदाविदः आग्नेष्टयो यज्ञे निरुम्पन्तये न प्रमिते अग्निक्वाता भृकिदं सौम्या पीतरं माजज्ञपः शाकेन स्तेषां पत्नी दाक्षायणी स्वधा तेभ्यो दधार कन्ये द्वे वयुनाम धारिणीं स्वधा उभे ते ब्रह्मादिन्यो ज्ञान विज्ञान पारगे भवस्य पत्नीं तु सती भव देव मनुव्रता आत्मना सदृशं पुत्रं नोलीभे गुणशीलतः पितरव्ये प्रतिरूपे स्वे भवानयागनसेरुषा अप्रोढे आत्मात्मा मजाने संवृताः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे विदुरमित्रसंवादे प्रथमोऽध्यायः। ओम हरि ओम वृंदावन विहारी लाल की जय। विदुर्वाच भवे शीलवतां सृष्टे दक्षो दुहितवत्सलः
विद्वेष करो तस्मानं वित्तात्मजा सतिम् कस्तं चरारुगोरं निर्विनं सन्धि विग्रहम् आत्मारां कथं ज्येष्ठं जगतो देवतं महत एतद्याथि मे ब्राह्मणं जागमतो सर्वस्य च विद्ये संयुता प्राणस्ते इति मे निषति मित्रवाच भूराजं दद्वित्वं महा यदानां जीभाविता पुरा विसृजाम सत्रे शमिता वर्षणः तथा मृगणा सर्वे सगुणा मुनियोगनयः ततः प्रवेश्य मिर्खयो दष्टावार्कमिव रोचिषा भ्राजमानं वितिर्मीकं उदन्तवनत्तसदः उत्तिष्ठन् सदस्यास्ते स्वाधीनभ्यं सहाग्नयः दिति वरिष्ठं सर्वं च तदभासचिकिचेतसः सदास्मितं भगवान् साधुं चे सत्कृतः अजं लोकगुरु नत्वा निशातदाज्ञाः प्राङ्गनिषण्णं मृडदृष्ट्वा नामृषन्न दनादितः उवाचं वामं चक्षुर्भ्यां वीक्षयं दमन्यव त्रितां ब्रह्मर्षयो मे सह देवा सहाग्नयः साधनां ब्रवतो वित्तं नाज्ञानं च मस्तरात् अयं च लोकपालानां यशोद्धनो निरन्तपः सद्राचितं पन्था येन समे दूषितः ये विशेषत्वा प्राप्तो यन्मे द्वैतकृतः वाणिविहाग्निमुखतः सारित्रीविषादुगतो गृहीत्वा मृगास्तां वाणिमर्कटोलोचनः प्रत्यानं विद्यदाहे वाचने कृतं नोचितं मम लुप्तक्रियास्त सुचये मानिने भिन्नसेतवे अच्छिन्नस्पदावाला शुद्राभिशतिं गिरम् प्रीत्यावासेषु घोरेषु प्रेतरभूतकरे वृतः अटट्यानपन्नोऽभ्युपत् केशो हसन्मे रुदन् चिताभस्माकृतस्नानः प्रेतसङ्गस्थिभूषणः शिवापदेशो हरिशिवे मत्तो मत्तजनप्रियः पतिं प्रमथं भूतानां कामोपात्रवगात्मानां तस्मास्मानाथाय नष्टशौचाय दुहर्तदे दत्तावतं मया साध्वे चोदिते परमेष्ठिनः मित्र्युवाच विनिविद्यं स्वगृहसम प्रतिमं व्यवस्थितं दक्षोपायनुस्पृशः शुद्धशक्तो प्रचकर्मे अयं च देवी जनमिन्द्र वेदानां जेयस्ततः सहभागं नो लभतां देवीर्दवगणाधपः निषग्धमानं सदस्यमुख्ये द्रक्षोगृता विसर्ज्य शापं तस्मादिकस्सं विदुत्तमन्यो रजगमामकोरवनिजं निकेतं दिव्याय शापं गृशानुग्राणि नन्दीश्वरो रोषकसादुषितः दक्षाय शापं विसर्ज दारुणं नो चान्योच्यतां द्विजाः एयमेव तस्यैर्मुनिनिस्यः भगवन्ते प्रद्वदते भृत्याज्ञं पृथक् दृष्टः सत्ततो विमुखो भवेत् गृहेषु कूटधर्मेषु सक्तो ग्रामसुखेक्षया कर्मतन्त्रं वितनुके वेदवादा विपन्नधिः बुद्धया परा विजिह्मित्वा विस्मृता सगते पशुः श्रीकामं सुवस्तिरां दक्षोपस्थो चिरात् विद्या बुद्धिर्विद्यायां कर्मप्यापशो जडः संसारणिभम्येतामाग्नो शर्वापविनामिनं गिरस्मृताया पुष्पिनाया मधुग्धेन ऊरिणा मध्या चोमस्तात्मानं सबरतेहद्विषम्मा सर्वक्षादिजं मन्त्रेण द्वितीविद्या पोभृता विद्यते क्रिया रामा यात्का विचन्नभिः तस्य व्यक्तशापः श्रुत्वा द्विजकुलायुरे भृगोः वृचस्य शापं ब्रह्मदण्डवृत्तम् भवद्वृद्धारां च ये च तानेने समद्भुताः पाखण्डिलस्तिभन्तो ताक्षीणि पन्थिनः नष्टो चामृडो धियो
यथा भस्मं दिशदारिणः विशन्तु देवदीक्षायां यत् देवं सुरावशम् ब्रह्म च ब्राह्मणस्यैव यद्रवं परिदण्डतः हेतुर्विधारणं पुण्णाम पाकण्डं यास्थितः एव हि लोकानां शिवपन्था सनातनः यं पूर्वेचानस्तं नात्मे जनार्दनः तद्ब्रह्म परमं विशुद्धं शतां वर्त सनातनं विग्रहजातं पाखण्डं देवो मित्रभूजलात् मित्रवाचौ तदेतं वदतं शापं भीर्गोचो भगवान् भवः निष्क्राम तथा किञ्चित् द्विनायि विषाणुगः ते अपि विश्वसृज सत्र सहस्रपरि पद्मपसरान् संविधायामहि श्वास यत्रेजं ऋषभो हरिः अव्यातमुखं यत्र गंगा यमुनचन्नता ब्रजेनात्मना सर्वे स्वस्वधाम उत्सवः श्रीमद्भागवते महापुराणे पारमहंस्या संहिताया चतुर्थस्कन्धे चक्षुषा पुनः विद्युध्याय हरि ओम तत् वृंदावन विहारी लाल की जय। इदं भवता भक्तानां यश्वानां दीयतः भवतं प्रमुखादीयः यश्वानि मनोरथा मित्रवाचौ सदा विदिष्टकरीवं कालो विध्रियमानयोः जागमातु ससुरस्यापि सुमहानिधि वचक्रमे यदा विशुदक्षसः ब्राह्मणां परिमेष्टिना प्रजापतिनां श्रीमादित्यतिशिं भवतः विष्ट्वां प्रतिपाचेनं विनिष्ठाना भयं च बृहस्पतिर्शवं नाम समायुवेकृतस्नानां तस्मिन्ने ब्रह्मचर्यः सर्वे देवर्षि पितृदेवताः आसन् कुलस्यानास्तं कल्पितेश भद्रिकाः ततस्रवं न भावी कीचरणां प्रजापत्यां सते दक्षायिनी देवी पितृयज्ञमहोत्सवं प्रजन्ति स्रवतो दिग्भ्यः उपदेवस्थितयः विमानाया स्वपृष्ठा निष्कण्ठी स्वभावसं दृष्ट्वा सविनयाभ्यासे लोलामृष्टे कुण्डला पतिं भूपतिदेवस्य संगदाभ्यभासत सत्युवाच प्रजापीतशीशुरस्यः सम्मेषां कृतं जगदापि तु यज्ञं मोत्सवमेकिलं वयं तथा सबाणः यत्त्वा भवन्तः जन्तिनः तस्मिन् भगिनो भद्रस्वगृहे ध्रुवं गमिष्यन्ति जलसख्यवः अहं च तस्मिन् भवताभिकामे सहोपणितं वरिसमुहूर्तं तत्रं सरसेननुभतिस्त्रमिलिताः मातृशशि किल्मदीयं मातरं द्रक्षीश्रोतकर्मणा महर्षि उन्नाचमुन्दासद्रुद्गमः त्वदेतचक्रस्तमायां विण्मुक्तं वती गुणात्रयकं तयाहं योगदेवित्यतेनः दीनादिशि भवभविक्षितं वसप्रसादभावडविसितोऽहम् अलङ्कृता सन्मुखावरुतः यासामिन्द्रासितकण्ठमण्डितः बभो विमाने कल्मविदः कथं सुतायाः पितृगणेन कौतुकं निसम्मदेयः स्ववर्षनिर्गते अनादृतं अभिभियन्ति सोद्रः वैदेशिकस्य कीर्तनं तन्मे प्रसीदिनिमर्तं वञ्चितं कर्तु भगवान् आकिनो व्रताहार्थे तस्नादशान् चक्षुषामं युतामानुगृहान् रचितः ऋषिर्वाचम् एवं कृतं प्रियार्भिषितः प्रत्याभृति प्रसन्न सुहृत्प्रियः संसारितो मर्दिनः प्रबन्धी कृष्णः यनातो विश्रुतदासनक्षतः श्रीभगवान् वाचम् वियोदितं सम्भनेव शोभने अनुहुतायभ्यभियन्ति वद्दुषुः ते यद्दापरितो दृष्टयो वल्यशान्मीवं मन्यमाणाः विद्यादृष्टं प्रवयकुलेः शतां गुणे खड्भ्रस्तमतीरे अस्मृतो हताया भृतमादृशः अशब्दा पश्यन्ति धाम भूयासां नेतादृशानां सर्वेक्षयां गृहान् कृत्यानां वस्ति आत्मानं यो न भव्यान् प्रतीक्षेयते
और वृत्तंगेनमाप्सते कथारक्षिणः वथते शिलमुखेर शीतिर्दान हृदयेन दूयता स्वानां यथा प्रकृद्दुरुतिभिः विवर्णसन्ति मतां निर्तानाः व्यक्तं तस्थं प्रजापतिः प्रजासेषुर्विशस्मताम् अथापि मानं पितृशतस्य दासं प्रतिपत्तियतः पापच्यमानेनं हृदानिन्द्रेन्द्रयः मद्भिद्वद्वानस्वः परं वेत्ति यथासुरा हरिं प्रत्युद्गमः शरणाभिवादन् बधीयते साधु मिथं सुमध्ये प्राज्ञे परस्पे पुरुषाय चेतसा विहासमेवं देहमानिनेने सत्त्वं विशुद्धं वसुदेव शब्दितं यदि तत् पुमानपावृतः सत्त्वे च तस्मिन् भगवान् वासुदेवो हत्योजो नमसा बधीयते तत्ते मृक्षोतितके हरदः दक्षवं निदूर्णहातिजेनं यो विश्वस्य जगतं वरुतमामम् विदानस्ते नत्तरः दीर्घानस्तपि मद्वचः भद्रं भवतया न ततो भविष्यति संभावित स्वजना पराभवो विदाच सतो मरणाय कल्पते मित्रवाचो एतावदुक्त्वा रामशङ्करः पतिन्नासं द्विविधं चिन्तयन् द्विदक्षं परिषदामभवा निष्कामकेशितं विदाशंसाम् सौदृशं प्रतिघातदुर्मणा सेनादिशं सुकृतालबिल्बवा भवन्तभान् प्रसं पुरुषातताः निदानं भवति क्रमणा नास्तः ततो विनिश्चं सति विहायतं शोकेन रोषेण च दुयिताहदा विचेरभक्तामिडसंविहाणां देशात्मनस्तेन मृत्प्रियः